ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ अथ पञ्चामृतैः स्नपयिष्ये अथ क्षीरम्। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्गथे। क्षीरस्नानं समर्पयामि। अथ दध्ना स्नपयिष्ये। ॐ दधिक्राव्णो अकारिषं जिष्णोरश्वस्य वाजिनाः सुरभिनो मुखाकरत्प्रणआयोंषितारिषत्। दधिस्नानं समर्पयामि। अथ घृतेन स्नपयिष्ये। ॐ घृतं मिमिक्षे घृतमस्य योनिर्घृते श्रुतो घृतं वस्य धाम। अनुष्वधमावहमादयस्व स्वाहा कृतं वृषभवक्षि हव्यम्। घृतस्नानं समर्पयामि। अथ मधुना स्नपयिष्ये। ॐ मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्त्वोषधीः मधुनक्तमुतोषसो मधुमत्पार्थिवं रजाः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्याः माध्वेर्गावो भवन्तु नः। मधुस्नानं समर्पयामि। अथ शर्करया स्नपयिष्ये। ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमां अदाभ्यः। शर्करास्नानं समर्पयामि। ॐ अथ फलेन स्नपयिष्ये। ॐ याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चं त्वं हसः। फलपञ्चामृतस्नानं समर्पयामि। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।